नमश्चण्डिकायै राजोवाच विचित्रमिदमाख्यातं भगवन्भवता मम देव्याश्चरितमाहात्म्यं रक्तबीजवधाश्रितम् भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकार चकारशुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्देशु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुरा संदर्शत उष्टपुटा क्रोधा देवी मुपाययो आजगा ममहावीर यशुंभो पिस्वले इर्वता हा निहंतुम चंडी कामको पात कृत्वा युद्धंत मात्र भी ततो युद्धमते वासी देव्या शुंभनि शुंभयो शरवर्षमते वो ग्रम्मे घयोरि वर्षतो हो ताडयामास खैरसुरेश्वरौ घैरसुरेश्वरौ निष्टं खड्गं चर्म चादायसुप्रभम् अताडयन्मूर्ध्सिंहं देव्यावाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेदचर्म चाप्यष्टचन्द्रकम् छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् कोपाध्वातो निशुम्भोऽथ शूलं जग्राहदानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविध्याथगदां सोऽपि चिक्षेपचण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्नाभस्मत्वमागता ततः प्रशास्तं तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले दश्मिन्य पतिते भूमौ निशुम्भे विक्रमे भातर्यतेव संक्रुद्ध प्रययो हन्तुम अम्बिकाम सरथस्तस्त थात्यु चेर गृहीत परमायुधैः भुजे रष्टाभिरथलेर व्याप्याशे संभवो नभः तमाजंतं समालोक्य देवे शंखम वादयत जा शब्दम चापि धनुष षष्टकारात एवदुस्सं पूरयामासककु भोनज घंटा सोनेन च समस्तदैत्यसैन्यानां तेजोवधविधायिना ततः सिंहो महानादैः स्त्यादितेभ्य महामदैः पूरयामास गगनम् गां तथैव रिशोदश ततःकाली समुत्पत्य गगनमुक्ष्मामताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टः समशिवं शिवदूती चकारः तैः शब्दैर सुरास्त्रे सुशुम्भः कोपं परं ययौ दुरात्मन् तिष्ठतिष्ठे दिव्याजहाराम्बिका यदा तदा जयेत्यभिहितं देवैराकाशसंस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ति वह्निकूटा भासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम् निर्घातनिस्वनो भो रोदितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रतिहताञ्छरान् चिच्छेदस्वशरैरुग्रैः शतशोथसहस्रशः ततः सा चण्डिका क्रुद्धाशूलेनाभिजघानतम् सतदाभ्यहतो भूमो मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवीं कालिङ्के केसरिणं तथा पुनश्च कृत्वा बाहू नामयुतं दनुजेश्वरः चक्रायुतेन दितिजश्चादयामासचण्डिकां ततो भगवति क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेद चक्राणि सुशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादायचण्डिकाम् अभ्यथावत अभ्यधावत वैहन्तुं दैत्यसैन्यसमावृतः तस्यापतत एवाशुगतां चिच्छेदचण्डिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुम्भमरार्दनम् हृदिविव्याधशूलेन वेगाविद्धेन चण्डिका भिन्नस्य तस्य शूलेन परः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोग्रादुमुष्ट्राक्षुण्डशिरोधरान् असुरांस्तांस्तथा काले शिवदूते तथापरान् कौमारीशक्तिनिर्भिन्नाः केचिन्ने शुर्महासुराः ब्रह्माणि मन्त्रपूतेन तो येनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वाराहीतुण्डखातेन केचिच्चूर्णीकृता भुवि खण्डखण्डं च चक्रेण वैष्णव्या दानवः कृताः वज्रेण चैन्द्रियहस्ताग्रविमुक्ते न, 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 न तथापरे केचिद्विनेश्वरसुराः केचिन्नष्टा महाभवात् भक्षिताश्चापरे कालेशिवदूतीमृगाधिपैः स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवीमाहात्म्ये नवमः श्रीजगदम्बार्पणमस्तु